Ram Ram Sarvebhyah. Welcome to Learning to Chant Sriman Narayanam, class 67. Gurureva gatir gurumeva bhaje gurunaiva sahasmi namo gurave na guroh paramam shishurasmi guroho matirasti gurau mama pahi guro Shrikanto matulo yasya janani sarvamangala janaka shankaro devaha tam vande kunjarananam पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. We shall begin with recitation from 36.6. Trishita, you can begin 35.6, not 36.6. Trishita, you can start 35.6. सौमित्रिस्त्वत्र शक्तिप्रहृतिगलदसुर्वात जानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तं कम्पितोर्वीतलमखिलचमो भक्षिणं व्यक्षिणोस्त्वम् गृह्णन् जम्भारि सम्प्रेषितरथ कवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैरिक्षसङ्घैः लङ्काभर्त्रा च साकन्निजनगरमगाः सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दय शूत्रपाशम् तावद्वाल्मीकिगेहे कृतवसतिरुपासूत सीतासुतौ ते वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतान् त्वय्याप्तु कामे क्षितिमविशदसौ त्वञ्च कालार्थितो भूः हेतोः सौमित्रिघाती स्वयमथ सरयूमग्ननिःशेष भृत्यैः साकन्नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम् सोऽयं मर्त्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्तिर्निरागस्त्यजनमपि भवेत् कामधर्मातिसक्त्या नो चेत् स्वात्मानुभूतेः क्वनु तव मनसो विक्रिया चक्रपाणे सत्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनुव्याधितापान् इति श्रीमन्नारायणीये श्रीरामावतारन्नाम पञ्चत्रिंशत्तमं दशकं समाप्तं. नारायणाखिलगुरो भगवन्नमस्ते. Good. Arjun, 36.1. अथ षट्त्रिंशत्तमं दशकम् अत्रेः पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिधः जातः शिष्यनिबन्धतन्द्रितमनाः स्वस्थश्चरन् कान्तया दृष्टो भक्ततमेन हेहयमहीपालेन तस्मै वरान् अष्टैश्वर्यमुखान् प्रदाय दधिथा स्वेनैव चान्ते वधम्
सत्यं कर्तुमथार्जुनस्य च वरं तच्छक्तिमात्रानतं ब्रह्मद्वेषि तदाखिलं नृपकुलं हन्तुं च भूमेर्भरं सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकाय सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्ववरजः पित्रो रथाः सम्मदम् लब्धाम्नाय गणश्चतुर्दशवया गन्धर्वराजे मनाक् आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया ताताज्ञातिगसोदरैः सममिमां छित्त्वाथ शान्तात् पितुः तेषां जीवनयोगमापिथवरं माता च ते दाद्वरान्. Good. Shardula Kirtan, simple only. Okay. Next sloka, fourth sloka, we shall go. Pitra Matrumude Stavahrita Viyat Dhenoh Nijat Ashramat Prasthaya Atha Bhrugoh Gira Himagirau Aradhya Gauripatim Labdhva Tatparashum Tadukta Danuja Chedi Mahastradikam Prapto Mitram Athakೃತವ್ರಣ ಮುನಿಂ ಪ್ರಾಪ್ಯ ಅಗಮಃ ಸ್ವಾಶ್ರಮಂ ಪಿತ್ರಾ ಮಾತೃಮುದೇ ಸ್ತವಾಹೃತವಿಯತ್ ಧೇನೋರ್ನಿಜಾತ್ ಆಶ್ರಮಾತ್ ಸ್ತವಾಹೃತವಿಯद्धೇನೋಃ ವಿಯद्धೇನೋಃ ಸ್ತವಾಹೃತವಿಯद्धೇನೋಃ
स्तवाहृतवियद्धेनोः निजादाश्रमात् निजादाश्रमात् प्रस्थायाथ भृगोः प्रस्थायाथ भृगोः गिरा हिमगिरौ गिरा हिमगिरौ आराध्य गौरीपतिम् आराध्य गौरीपतिम् लब्ध्वा तत्परशुम् तदुक्तदनुजच्छेदी तदुक्तदनुजच्छेदी महास्त्रादिकम् प्राप्तो मित्रम् अथाकृतव्रणमुनिम् प्राप्यागमस्वाश्रमम् पित्रा मातृमुदेस्तवाहृत पित्रा मातृमुदेस्तवाहृत वियद्धेनोर्निजादाश्रमात् पित्रा मातृमुदे स्तवाहृत वियद्धेनोर्निजादाश्रमात् पित्रा मातृमुदेस्तवाहृत वियद्धेनोर्निजादाश्रमात् पित्रा मातृमुदेस्तवाहृत वियद्धेनोर्निजादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिम् प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिम् प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिम् प्रस्थायाथ भृगोर्गिरा हिमगिरावाराध्य गौरीपतिम् लब्ध्वा तत्परशुं तदुक्त दनुजच्छेदी महास्त्रादिकम् लब्ध्वा तत्परशुं तदुक्तदनुजच्छेदी महास्त्रादिकम् प्राप्तो मित्रमथाकृतव्रणमुनिम् प्राप्यागमस्वाश्रमम् प्राप्तो
मित्रमथा कृतव्रणमुनिं प्राप्यागमस्वाश्रमम् प्राप्तो मित्रमथा कृतव्रणमुनिं प्राप्यागमस्वाश्रमम् प्राप्तो मित्रमथा कृतव्रणमुनिं प्राप्यागमस्वाश्रमम् पित्रा मातृमुदे स्तवाहृतवियद्धेनोर्निजादाश्रमात् प्रस्थायाथ भृगोर्गिरा हिमगिरा वाराध्य गौरीपतिं लब्ध्वा तत्परशुं तदुक्तजनुजच्छेदी महास्त्रादिकम् लब्ध्वा तत्परशुं तदुक्तदनुदच्छेदी महास्त्रादिकम् प्राप्तो मित्रमथा कृतव्रणमुनिं प्राप्यागमस्वाश्रमम्. Good. Second, next, fifth shloka. Rishita. आखेट उपगतोऽर्जुनः सुरगवी संप्राप्त संपद्गणैः त्वत्पित्रा परिपूजितः पुरगतः दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुम् सचिवन्ययुङ्क्त कुधियातेनापि रुन्धन्मुनि प्राणक्षेप सरोष गोहतचमू चक्रेण वत्सो हृतः आखेटोपगतः अर्जुनः सुरगवी संप्राप्त संपद्गणैः त्वत्पित्रा परिपूजितः पुरगतः दुर्मन्त्रिवाचा पुनः
दुर्मन्त्रिवाचा पुनः दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवम् गाङ्क्रेतुं सचिवम् गाङ्क्रेतुं सचिवम् न्ययुङ्क्तकुधिया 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 तेनापि रुन्धन्मुनि तेनापि रुन्धन्मुनि तेनापि रुन्धन्मुनि प्राणक्षेपसरोष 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 गोहतचमूचक्रेण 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 वत्सोहृतः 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 आखेटोपगतोऽर्जुनः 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 सुरगवी सम्प्राप्तसम्पद्गणैः सुरगवी सम्प्राप्तसम्पद्गणैः सुरगवी सम्प्राप्तसम्पद्गणैः आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः त्वत्पित्रा परिपूजितः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः पुरगतो दुर्मन्त्रिवाचा पुनः पुरगतो दुर्मन्त्रिवाचा पुनः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवन्ययुङ्क्त गाङ्क्रेतुं सचिवन्ययुङ्क्त गाङ्क्रेतुं सचिवन्ययुङ्क्त कुधिया तेनापि कुधिया तेनापि कुधिया तेनापि रुन्धन्मुनिप्राणक्षेप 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 सरोषगोहतचमूचक्रेण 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 वत्सोहृतः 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 गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिप्राणक्षेपसरोषगोहतचमूचक्रेण रुन्धन्मुनिप्राणक्षेपसरोषगोहतचमूचक्रेण रुन्धन्मुनिप्राणक्षेपसरोषगोहतचमूचक्रेण
गां क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन् मुनिप्राणक्षेप सरोषगोहत चमूचक्रेण वत्सो हृतः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन् मुनिप्राणक्षेपसरोषगोहत चक्रेण वत्सो हृतः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन् मुनिप्राणक्षेपसरोषगोहत चक्रेण वत्सो हृतः आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन् मुनिप्राणक्षेपसरोषगोहत चक्रेण वत्सो हृतः. Very good. Next Arjun, shloka number 6. Anybody has some doubts in the shloka, you can type out the question on the question panel. I'll answer it later. Today we shall not have separate question session. We might have some student presentations. Arjun. Shukroজ্জীবিতা शुक्रोज्जीवित तातवाक्य चलितक्रोधः चलितक्रोधः सख्यासमम् बिभ्रुध्यात महोदर उपनिहितम् चापं कुठारं शरान् आरूढः सह वाहयन्त्रिकरथम् माहिष्मतीम् आविशन् वाग्भिः वत्सम् अदाशुषि क्षितिपतौ सम्प्रास्तुताः सङ्गरम्. Second line is bibhrat only. I had a confusion. I think that's a mistake here on the screen. It's not bibhrut. My first teaching was wrong. The script is also wrong. It is bibhrat, not bibhrut. It's just ukar, not ukar. Bibhrathyatam. Okay. Now, Shukrojjivita तातवाक्यचलित
तातवाक्यचलित तातवाक्यचलित क्रोधोऽथ सख्या समम् क्रोधोऽथ सख्या समम् क्रोधोऽथ सख्या समम् बिभ्रद्ध्यात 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 महोदरोपनिहितम् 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 चापं कुठारं शरान् चापं कुठारं शरान् चापं कुठारं शरान् आरूढः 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 सह वाहयन्त्रिकरथम् सह वाहयन्त्रिकरथम् सह वाहयन्त्रिकरथम् सह वाहयन्त्रिकरथम् माहिष्मतीमाविशन् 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 वाग्भिर्वत्सम् वाग्भिर्वत्सम् अदाशु शिक्षितिपतौ अदाशु शिक्षितिपतौ सम्प्रास्तुथाः सङ्गरम् सम्प्रास्तुथाः सङ्गरम् शुक्रोज्जीविततातवाक्यचलित शुक्रोज्जीविततातवाक्यचलित क्रोधोऽथ सख्या समम् क्रोधोऽथ सख्या समम् शुक्रोज्जीविततातवाक्यचलित क्रोधोऽथ सख्या समम् शुक्रोज्जीविततातवाक्यचलित क्रोधोऽथ सख्या समम् शुक्रोज्जीविततातवाक्यचलित क्रोधोऽथ सख्या समम् बिभ्रद्ध्यातमहोदरोपनिहितम् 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 चापं कुठारं शरान् चापं कुठारं शरान् चापं कुठारं शरान् बिभ्रद्ध्यातमहोदरोपनिहितं चापं कुठारं शरान् बिभ्रद्ध्यातमहोदरोपनिहितं चापं कुठारं शरान् बिभ्रद्ध्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सह वाहयन्त्रिकरथम् आरूढः सह वाहयन्त्रिकरथम् आरूढः सह वाहयन्त्रिकरथम् माहिष्मतीमाविशन् माहिष्मतीमाविशन् आरूढः सह वाहयन्त्रिकरथम् माहिष्मतीमाविशन् आरूढः सह वाहयन्त्रिकरथम् माहिष्मतीमाविशन्
आरूढः सः वाहयन्त्रिकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशुषि वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्रास्तुथाः सङ्गरम् क्षितिपतौ सम्प्रास्तुथाः सङ्गरम् क्षितिपतौ सम्प्रास्तुथाः सङ्गरम् वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्रास्तुथाः सङ्गरम् वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्रास्तुथाः सङ्गरम् वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्रास्तुथाः सङ्गरम् शुक्रोज्जीविततातवाक्यचलितक्रोधोऽथ सख्या समम् बिभ्रध्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सः वाहयन्त्रिकरथं आरूढः सः वाहयन्त्रिकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशुषि क्षितिपतौ सम्प्रास्तुथाः सङ्गरम्. Good. Shloka number 7. पुत्राणाम् अयुतेन सप्तदशभिः चाक्षौहिणीभिः महासेनानीभिः अनेकमित्र निवहैः व्याजृम्भित आयोधनः सद्यः नो महाप्राण सद्यः त्वत्ककुठार बाणविदलत् निःशेष सैन्योत्करः भीतिप्रद्रुत नष्टशिष्ट तनयः त्वामापतत् हेहयः पुत्राणामयुतेन सप्तदशभिश्च
महासेनानीभिः महासेनानीभिः अनेकमित्रनिवहैः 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 व्याजृम्भित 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 आयोधनः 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 व्याजृम्भितायोधनः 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 सद्यस्त्वत्ककुठार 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 बाणविदलन् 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 निःशेषसैन्योत्करः सैन्योत्करः निःशेषसैन्योत्करः भीतिप्रद्रुत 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 नष्टशिष्टतनयः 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 त्वामापतद्धेहयः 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 पुत्राणामयुतेन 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 सप्तदशभिश्चाक्षौहिणीभिः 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 महासेनानीभिरनेक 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 मित्रनिवहैः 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 व्याजृम्भितायोधनः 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 सप्तदशभिश्चाक्षौहिणीभिरनेकमित्रनिवहैः सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेक मित्रनिवहैः सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्रनिवहैः पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्रनिवहैर्व्याजृम्भितायोधनः पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्रनिवहैर्व्याजृम्भितायोधनः पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्रनिवहैर्व्याजृम्भितायोधनः सद्यस्त्वत्ककुठारबाण सद्यस्त्वत्ककुठारबाण त्वत्ककुठार सद्यस्त्वत्ककुठारबाण सद्यस्त्वत्ककुठारबाण विदलन्निःशेषसैन्योत्करः विदलन्निःशेष्य सैन्योत्करः विदलन्निःशेष्य निःशेष सैन्योत्करः विदलन्निःशेष
निःशेषसैन्योत्करः सद्यस्त्वत्ककुठारबाणविदलन्निःशेषसैन्योत्करः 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 भीतिप्रद्रुतनष्टशिष्टतनयः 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 त्वामापतद्धेहयः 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 भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामापतद्धेहयः भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामापतद्धेहयः भीतिप्रद्रुतनष्टशिष्टतनयस्त्वात्मा त्वामापतद्धेहयः पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महा सेनानीभिरनेकमित्रनिवहैर्व्याजृम्भिता योधनः सद्यस्त्वत्ककुठारबाणविदलन् निःशेषसैन्योत्करः भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामापतद्धेहयः त्वामापतद्धेहयः गुड वेरी नेक्स्ट श्लोक कृषिता श्लोक 8 लीलावारित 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 नर्मदा जल नर्मदा जल नर्मदा जल वलत् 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 लंकेश गर्वापः लंकेश गर्वापः लंकेश गर्वापः श्रीमद्बाहुसहस्र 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 मुक्तबहु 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 शस्त्रास्त्रम् शस्त्रास्त्रं शस्त्रास्त्रं निरुन्धन्नमुम् निरुन्धन्नमुं निरुन्धन्नमुं चक्रे त्वय्यथ चक्रे त्वय्यथ चक्रे त्वय्यथ वैष्णवेऽपि विफले वैष्णवेऽपि विफले वैष्णवेऽपि विफले बद्ध्वा हरिम् बद्ध्वा हरिं बद्ध्वा हरिं त्वां मुदा त्वां मुदा ध्यायन्तम् ध्यायन्तं ध्यायन्तं चितसर्वदोषम् चितसर्वदोषं चितसर्वदोषम् अवधीः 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 सोगात् परम् सोगात् परं सोगात् परं ते पदम् ते पदं ते पदं third line it is buddhva. I said it wrongly. The text is correct. It is buddhva only. I said it. Leelavarita लीलावारित लीलावारित नर्मदा जलवलत् नर्मदा जलवलत्
नर्मदा जलवलत् लङ्केश गर्वापः लङ्केश गर्वापः लङ्केश गर्वापः श्रीमद्बाहुसहस्र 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 मुक्तबाहुशस्त्रास्त्रम् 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 निरुन्धन्नमुम् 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 चक्रे त्वय्यथ चक्रे त्वय्यथ चक्रे त्वय्यथ वैष्णवेऽपि विफले वैष्णवेऽपि विफले वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा बुद्ध्वा हरिं त्वां मुदा बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं छितसर्व ध्यायन्तं छितसर्व ध्यायन्तं छितसर्व दोषमवधीः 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 सोगात् परन्ते पदम् सोगात् परन्ते पदम् सोगात् परन्ते पदम् लीलावारितनर्मदा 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 जलवलल्लङ्केशगर्वापः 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 श्रीमद्बाहुसहस्रमुक्त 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 बहुशस्त्रास्त्रं निरुन्धन्नमुम् बहुशस्त्रास्त्रं निरुन्धन्नमुम् बहुशस्त्रास्त्रं निरुन्धन्नमुम् लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् लीलावारितनर्मदा जलवलल्लङ्केशगर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरुन्धन्नमुम् चक्रे त्वय्यथ वैष्णवेऽपि चक्रे त्वय्यथ वैष्णवेऽपि चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा विफले बुद्ध्वा हरिं त्वां मुदा विफले बुद्ध्वा हरिं त्वां मुदा
चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं छित सर्वदोषमवधीः ध्यायन्तं छित सर्वदोषमवधीः ध्यायन्तं छित सर्वदोषमवधीः सोगात् परन्ते पदम् सोगात् परन्ते पदम् सोगात् परन्ते पदम् ध्यायन्तं छित सर्वदोषमवधीः सोगात् परन्ते पदम् ध्यायन्तं छित सर्वदोषमवधीः सोगात् परन्ते पदम् ध्यायन्तं छित सर्वदोषमवधीः सोगात् परन्ते पदम् लीलावारितनर्मदा जलवलल्लङ्केश गर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रन् निरुन्धन्नमुम् चक्रे त्वय्यथ वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं छित सर्वदोषमवधीः सोगात् परन्ते पदम्. Good. We'll have only 2 more lines of the next shloka. We have 3-4 minutes remaining. Arjun, the first 2 lines we will take. Arjun. Bhuyo bhuyah भूयः भूयः amarshita. Hey, we can't hear you, Arjun. Suddenly. Bhuyah, I heard. Amarshita, I didn't hear. No, I can't hear you still. No, still can't hear. You try in between. Trishita. अमर्षित अमर्षित हे हयात्मज हे हयात्मज हे हयात्मज गणैस्ताते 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 हते रेणुकाम् हते रेणुकाम् हते रेणुकाम् आघ्नानाम् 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 हृदयन्निरीक्ष्य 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 बहुशो घोराम् बहुशो घोराम् बहुशो घोराम् प्रतिज्ञां वहन् प्रतिज्ञां वहन् प्रतिज्ञां वहन् भूयो मर्षित भूयो मर्षित भूयो मर्षित हे हयात्मजगणैः हे हयात्मजगणैः हे हयात्मजगणैः ताते हते रेणुकाम् ताते हते रेणुकाम् ताते हते रेणुकाम् आघ्नानां हृदयम् आघ्नानां हृदयम् आघ्नानां हृदयम् निरीक्ष्य बहुशः निरीक्ष्य बहुशः निरीक्ष्य बहुशः घोरां प्रतिज्ञां वहन् घोरां प्रतिज्ञां वहन् घोरां प्रतिज्ञां वहन् भूयो मर्षित हे हयात्मज
भूयो मर्षित हे हयात्मज भूयो मर्षित हे हयात्मज गणैस्ताते हते रेणुकाम् गणैस्ताते हते रेणुकाम् गणैस्ताते हते रेणुकाम् भूयो मर्षित हे हयात्मज गणैस्ताते हते रेणुकाम् भूयो मर्षित हे हयात्मज गणैस्ताते हते रेणुकाम् भूयो मर्षित हे हयात्मज गणैस्ताते हते रेणुकाम् आघ्नानां हृदयन्निरीक्ष्य आघ्नानां हृदयन्निरीक्ष्य आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् बहुशो घोरां प्रतिज्ञां वहन् बहुशो घोरां प्रतिज्ञां वहन् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् First two lines. भूयो मर्षित हे हयात्मज गणैस्ताते हते रेणुकाम् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन् Good. Okay. Next, this Dashakam has 11 shlokas. So we will take 2.5 more shlokas remaining. Then next week is Krishna Avatara beginning. So you can inform all others who might have missed the classes. So we will begin with Krishna Avatara. Those any new students who want to join also, they can start from Krishna Avatara. You can always start from anywhere, but where people like some checkpoints. So we will begin with 37th Dashakam, which is Krishna Avatara. Sandra Datano. I will tell these 5.5 shlokas now. Some people are saying finish that shloka. It's beyond time. It is okay for some people to go at 5-10 minutes beyond time, but many people, each one will have some appointments and we are in different time zones. So we'll end the class and we will take some student recitations today. So you can, if I have not answered your questions during the class, then please tell me. They've asked when is the next memory test. Memory test, I am planning to keep it from 31 to 36, 6 dashakams. So after I finish this dashakam, I will keep it. So after 2 weeks after I finish. So next week I will finish. 2 more weeks after that you will have to prepare. So at least 3 more weeks. Okay. So I think other questions have been answered. If I have not answered the questions during the thing, you may re-ask, you may retype them. I will tell these 5.5 shlokas now, starting from 4. Pitra matrumudestava hritaviyadhenor-nijadashramat prasthayatha bhrigorgira himagira varadhya gauripatim labdhva tatparashunta dukta danujachchedi mahastradikam प्राप्तो मित्रमथा कृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आखेटोपगतोऽर्जुनः सुरगवी सम्प्राप्तसम्पद्गणैः त्वत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवन्ययुङ्क्तकुधिया तेनापि रुन्धन्मुनिप्राणक्षेपसरोषगोहत चमूचक्रेण वत्सोहृतः शक्रोज्जीविततातवक्यचलितक्रोधोतसख्य शुक्रोज्जीविततातवक्यचलित क्रोधोऽथ सख्या समम्
बिभ्रद्ध्यातमहोदरोपनिहितं चापं कुठारं शरान् आरूढः सह वाहयन्त्रिकरथं माहिष्मतीमाविशन् वाग्भिर्वत्समदाशु शिक्षितिपतौ सम्प्रास्तुथाः सङ्गरम् पुत्राणामयुतेन सप्तदशभिश्चाक्षौहिणीभिर्महासेनानीभिरनेकमित्रनिवहैर्व्याजृम्भिता योधनः सद्यस्त्वत्ककुठारबाणविदलन्निःशेषसैन्योत्करः भीतिप्रद्रुतनष्टशिष्टतनयस्त्वामापतद्धेहयः लीलावारितनर्मदा जलवलल्लङ्केशगर्वापहः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रन्निरुन्धन्नमुम् चक्रे त्वय्यथ वैष्टवेऽपि विफले बुद्ध्वा हरिं त्वां मुदा ध्यायन्तं छित सर्वदोषमवधीः सोगात् परन्ते पदम् भूयोमर्षितहेहयत्मजगणैस्तातेह ते रेणुकाम् आघ्नानां हृदयन्निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन्. We'll stop there. Questions I receive. If you are not receiving any mail, please send me a mail at rama.vyoma. I will add you. I think that is that. Anybody who is interested in recitation, you can raise your hands. We'll have only few recitations, not many. Each of you will recite 2 lines. Okay. I will start from 35.6, where we started revision today. Each of us will recite two lines. 2 lines. The next person will recite the next 2 lines. Other questions like sending a link, please mail me. I will send you the link if you mail me. There is some link, some person asked. That is enough. A lot of people presentation, too many people, that is enough. We will start with Vimala Sridharan, 35.6, first 2 lines. Then Mohana Sundara Rajan. Vimala Shashidharan or Mohana Sundara Rajan. You can unmute yourself and start the recitation. One of you unmute. Ram. Soumitra. Grinhan Jambari Sampreshita Ratavati. The one on the screen. Saumitristmatra. I am Mohana Sundarajan. Yes. No. I am saying recite 35.6. Saumitristmatra. Sorry. Ram. Saumitristmatra Shakti Pragridi Kalada Sarvada Janita Shaila Granat Prananubedo Yakrunata Tushriddishlaginam Meghanadam. Okay, enough. That Kusriti, it should be Sakara, not Shakara. And first line, you didn't say Asu, you said Asurvata. And Mahapranas also should improve. Okay. Kaladashurvada. Okay, sorry. Thank you. There should be a difference between Sa and Sha. That is not coming. Okay. Sa. You have to say Saraswati properly. Next, Ranjani Sundar, 3rd and 4th line. Then Radha Ramo. Ranjani Sundar, unmute yourself. Ram Guruji. Ranjani Sundar. Yes. Tell from Mayakshobeshu. Okay. Mayakshobeshu Vaibhishana Vachana Hritastambhana Kumbhakarnam Sampraptam Kampitor Vitalam Akila Chamubakshinam Yakshinostvam. There are a lot of Bhakara Mahapranas. There is Shobheshu, Stambhanaha, Vaibhishana. All the Bhakara didn't come. Instead, the Mahaprana came in this Takara here and Ka here. So you have to be careful.
The Okay. Mahaprana should come where it should come, and it should not come in other places. Okay, thank you. Still, you can practice with someone. Okay. Yeah. Somebody asking, the mail ID is available on every slide below. My mail ID is there for whatever question. Radha Ram Mohan, 35.7. नमस्ते सर. Namaste. गृह्णन् जम्भारि सम्प्रेषितरथः कवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमभलामग्निशुद्धं प्रगृह्णन् शुद्धां प्रगृह्णन्. Most 95% everything is good. It's come almost only the flow, probably some practice. Otherwise, Mahaprana is sitting very well. Good. Thank you, sir. Thank you. Suvarna Sudagoni, 3rd and 4th line. Then Asha Vishwanath Nath. Suvarna Sudagoni. Oh, I muted you. Oh, Ram. 3rd and 4th. देवश्रेणीवरोज्जीवित समरमृतैरक्षतैर्वृक्षसङ्घैः लङ्काभद्रा च निजनगरमगाः सप्रियः पुष्पकेणा. Good. Very good. Asha Vishwanath, first 2 lines. Next door. Ram Guruji. प्रीतो दिव्याभिषेकैरयुत समधिकान्वन्तरान् पर्यर्वन्ति मैथिल्या पापवाचा शिव किलता गर्भिणीभ्याहासि. Garbhinim अभ्याहासि. They have improved a lot. A lot of improvement has happened. That Hindi, when reading, sometimes that Hindi things comes off. And the way you read, it's okay. Thank you very much. Lot of improvement has happened. Very good. Bhuvana Krishnan, 3rd and 4th line. Then Jyoti Shanai. Bhuvana Krishnan. Shatrughnena. You can unmute yourself. Or Jyoti Shanai, yes, 3rd line. Okay, Ram Guruji. Ram. शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रादयश्चूद्रपाशं तावद्वाल्मीकिगेहे कृतवसतिरुपासूतसीतासुतौ ते. Good. Most was right. Prardayah, the rakara, second rakara didn't come. Prardayah should come. Pradayas. No, not prar. Prar, irr should. Prardaya. Okay, Pradayas. Okay. Bhuvana Krishnan, first 2 lines, 9th shloka. वाल्मीकेस्त्वत्सुतोद्गापितमधुरकृतेराज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे क्षितिमविशदसौ त्वं च कालार्तिथो भूः. The flow is good. Only the Mahaprana, Madhura, Dhakara, Kala, Arthito. The Mahaprana separately you have to practice. Okay, it comes slowly. Okay. Otherwise, it's good. Next, the 3rd and 4th line, Kalyani Rajagopalan. Then Maragadam. Rama ji, can you hear me? Yes, tell me. हेतो सौमित्री गाति स्वयमथ सरयू मग्ननिःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देववैकुण्ठमाद्यम्. Okay, very good. Very good. Maragatam, Shloka 10. Thank you. Vanakkam Guruji. Namaste. Soyam. सोऽयं मध्यावतारस्तव खलु नियतं मर्त्यशिक्षार्थमेवं विश्लेषार्थिर्निरागसत्यजनमपि भवेत् कामधर्मा निसत्या. It was good. Niragasthyajanam, you said something else. Niragasthyajanam should come.
Okay, sir. Okay. Thank you, sir. Sai Preeti, third and fourth line. Then Shubha Ganesh, next to the Dashkam. नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रि Simple word. नो चेत् स्वात्मानुभूते क्वनु तव मनसो विक्रिया चक्रपाणे सत्वं सत्त्वैकमूर्ते पवनपुरपते व्याधुनो व्याधितापान्. Good. This Swatmanubhute, that visarga, before, when it comes before ka, the H sound should be heard from the throat. Bhute, kwanu should come. It's called Jipamuli. Okay. Good. Next, Shubha Ganesh. Next, Dashakam, first shloka, first two lines. Then Vasudha Srinath. अत्रे पुत्रतया पुरा त्वमनसूयायां हि दत्ताभिदः जातः शिष्यनिबन्धतन् तन्त्रिमतनाः स्वच्छचरणकान्तया. Simple words. Well, when the words become bigger, you are running through without tandrita manaha swasthascharan. So that you have to be slow, you have to understand the word, and then you know the letters. Because it is bigger words, you are jumping through. That should not happen. Listen to when it is split, and then it is not that you can't pronounce or anything. It's not difficult. It has to be split into smaller syllables so that you get them right. Tandrita manas swasthascharan kantaya should come. And the word becomes big. For the eyes, it looks very too big, very difficult word. The word is not difficult, it's just long. So practice it. Sir. Vasudha Srinath, third and fourth line. Then Venkateshwara Gopal. Those who have finished reciting, put your hands down, please. Vasudha Srinath, you can unmute yourself. Venkateshwara and Gopala, please, or unmute yourself, one of you. Venkateshwara and Gopala, third and fourth line. Drishto भक्ततमेन हेहय महीपालने तस्मै वराने अष्टैश्वर्यमुखान् प्रदाय ददितस्वेनैव चान्ते वधम्. The palena became palane, nothing else. Everything else was fine. Sir, in this 36:7, second line, it will be not Mitra, Mantri, because Kartavirya is going for fighting along with commanders and ministers. 7 here. Parshuram Avataram. It's not Mitra, it is a Mantri. Okay. Mantri, Mitra. Okay, I will see SN Shastri, and both are there. Because I know. Both pathas are there. I understand. We are saying Kartavirya Arjuna is going along with his mantris. You can call the mantri as Mitra. Both more than that, he is going for fighting. He is waging a war. Correct. He will not go with friends. No. Your friends, you say, make your army, right? That way. No, that is not wrong. I understand your perspective. So in that book, both are given. I think in one of the books in the bracket, it is given as mantri. I will see the Asyan Shastri. See, when you say Jarasandha comes to fight along with his friends like Shishupala, that is fine. Shishupala is not a mantri, he is a friend. So the friends take that side. That way is also fine. Both are agreeable. Let us see. Okay. Sir, in this Samasta Padam and the word with so many sandhis, how are you splitting? You are splitting differently at different places depending on the Samasta Padam cannot be split, you know. Samasta Padam cannot be split technically, but while teaching, it cannot be taught together also. So this 8th shloka, for example, starting from first letter till Astram, till the second line halfway through is one word. You cannot teach it like that in the beginning. So while teaching, you have to split just the words. You should not split samasa. Leela is one word, Varita is one word, Narmada is one word. They are all put together in the samasa. There is no sandhi there. And technically, we cannot tell them separately. But while teaching, you have to teach separately like that. You have to
teach us the word. That does not mean I split Leelava, Ritanar, Madajala. That I cannot split like that. I have to split proper words, but it can be split into Samasa while teaching. Later, while telling, you have to tell it together only. Okay. Dhanyavad, sir. Dhanyavad. I think only one last person, Ramesh Jayaraman. You can finish this Sanjato no, Satyam Kartum. First 2 lines. Satyam kartumatharjunasya cha varam tachaktimatra natam brahma dveshitadakhilan nripakulan hantum cha bhumir bharam. You also improved a lot. It is not Brahma Dveshi, it's Brahma Dveshi. Akara is Hrasva. Brahma Dveshi. Brahma dveshitadakhilan nripakulam hantum cha bhumir bharam. Okay. Sarvebhya Ram Ram Ram. Good recitation. All of you are improving very well. Keep practicing. We will see you next Saturday. Shubhamastu. Shubha Ratri.